श्रीमद्भगवद्गीते नवम अध्यायः राजविद्या राजकुक्ययोगः। श्रीभगवानुवाच इदं तु ते कुक्यतमं प्रवक्ष्याम् अनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजकुक्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं शुशुकं कर्तुमव्ययम्। अश्रद्धदाना पुरुषा धर्मस्यास्य भरन्तप अभ्राव्य मां निवर्धन्ते मृत्यो संसारवर्त्मनि। मया ततमितं सर्वं जगदव्यक्तमूर्तिना मस्तानि सर्वभूतानि न चाकं देष्वस्थितः न च मत्सानि भूतानि पश्य मे योगमैश्वर्यं। भूतप्रणनभूतस्थो ममात्मा भूतभावनः यदाकाशस्थितो नित्यं वायु सर्वत्र गोमगान् तथा सर्वाणि भूतानि मस्तानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवचं प्रकृतेर्वचात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय। उदासीनवदासीनम् अशक्तं तेषु कर्मसु मया त्यक्षेण प्रकृतिः श्रूयते सचराचरं। हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम्। मोगाचामोघकर्माणो मोहज्ञानाविचेषतः राक्षसीमासुरं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां भारत दैवीं प्रकृतिमाश्रिताः भजन्ति अनन्यमनसो ज्ञात्वा भूतादिमव्ययं। सततं कीर्तयन्तो मां यदन्तच्च दृढव्रताः नमस्यन्तच्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम्। अहं क्रतुरहं यज्ञः स्वताहमहमौषधं मन्त्रोऽहम् अहमेवाज्यम् अहम् अग्निरहं युकुतं पिताहमस्य जगतो माता धाता पितामहः। वेद्यं पवित्रमोङ्घार रुक्षाम यजुरेव च कदिर्भर्ता प्रभुक्षाक्षी निवासचरणं सुकृत् प्रभव प्रलयस्थानं नितानं बीजमव्ययं। तभाम्यहमहं वर्षं निकृकण्णां युसृजामि च अमृतं चैव मृत्युश्च सदसच्चाकममर्जुन। त्रैविद्या मां सोममा भूता पापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। धेमुन्यमासाद्य सुरेन्द्रलोकम् अच्नन्ति दिव्यान् दिवि देवभोगान्। देतं भुक्त्वा स्वर्गलोकं विचालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति। एवं त्रिधर्ममनुप्रपन्ना कदा कथं कामकामा लभन्ते। अनन्या चिन्तयन्तो मां ये जना पर्युभाषते देशानित्याभियुक्तानां योगक्षेमं वहाम्यहं। ये अभ्यन्यत देवता भक्ता यजन्ते सत्तयान्विताः तेऽपि मामेव कौन्तेय यजन्य विधिपूर्वकम्। अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तो मामभिजानन्ते तत्त्वेनादच्छयन्ति ते। यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूते च यान्ति मत्याजिनोऽपि माम्।